मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इदानीं ध्रुवमपायपादानम् इत्यतः आरभ्य एकवारं पठामः। वैयाकरणसिद्धान्तकौमुद्यनुसारं केवलं मूलभागं कः पठितुं शक्नोति? अहं पठामि महोदय। एवमेवम् अवश्यं महोदय। सूत्रस्य संख्या सूत्रं सूत्रवृत्तिः यथा पुस्तके वर्तते तथा पुस्तकं दृष्ट्वा पठन्तु। मम पार्श्वे पुस्तकम् अस्ति। सूत्रं ध्रुवमपाये अपादानं। ध्रुवमपाये अपादानं इत्यस्य सूत्रस्य संख्या महोदय? व्याख्यानं न कर्तव्यं, केवलं पठनीयं। पुस्तकं दृष्ट्वा पठनीयं। तत्र कौमुदी सूत्रसंख्या 589। कौमुदी संख्या सूत्रसंख्या 589 586 षडशीत्युत्तरपञ्चशतं पृष्ठ सूत्रसंख्या कौमुद्यां, न तु अष्टाध्याय्याम्। पश्चातः पूर्वं एकवारं सर्वैः पठनीयं प्रति सप्ताहम्। अतः सर्वेषां हस्ते पुस्तकम् आवश्यकम्। येन प्रेषितं PDF तदस्ति तत्तु वाट्सप् गणेपि अस्ति, परन्तु भवतां हस्ते किमस्ति? भवतां हस्तेपि पुस्तकम् आवश्यकम्। इदानीम् अन्तर्जाले लभ्यते। तत् पुटम् अन्वेषयामि। तदेव महोदय, सूत्रसंख्यां पश्यतु। 586 सूत्रसंख्या झटिति लभ्यते। प्राप्तम्? अन्ये भवता प्रेषितं वाट्सप् PDF द्रष्टुं पठामि। तत्र केवलं कोष्टकमस्ति, सम्पूर्णं पुस्तकं नास्ति। तत्र केवलं कण्ठस्थीकरणदृष्ट्या केवलम् एकं सूत्रं, सूत्रस्य अर्थः, उदाहरणं तावदेव अस्ति। सम्पूर्णं तत्र नास्ति, नाम सम्पूर्णदलप्रयोजनादिकं विवरणं सर्वं नास्ति। इदानीं सम्पूर्णं विवरणं पुस्तके यथा अस्ति तथा। अहं प्रष्टुं शक्नोमि। प्राप्तं वा? आम् अवश्यं। ध्रुवमपाये पादानम् अपायो विश्लेषः तस्मिन् साध्ये ध्रुवमवधिभूतं कारकम् अपादानं स्यात्। ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात्। अपादाने पंचमी ग्रामात् आयाति धावतः अश्वात् पतति। धावतः अश्वात् पतति। कारकं किं? वृक्षस्य पर्णं पतति। जुगुप्सा विराम
प्रमाद अर्थानाम् प्रमादाय उपसंख्यानम् अर्थानाम् उपसंख्यानम् पापात् जुगुप्सते विरमति धर्मात् प्रमाद्यति इति अपरं सूत्रं भीत्रार्थानां भयहेतुः भयार्थानां त्राणार्थानां च प्रयोगे भयहेतुः अपादानं स्यात् चोरात् बिभेति चोरात् त्रायते भयहेतुः किम् अरण्ये बिभेति त्रायते अरण्ये बिभेति अरण्ये त्रायते समीचीनम् अपरं अग्रे अग्रे पठन्तु केपि समीचीनं महोदय धन्यवादः महोदय हा वैयाकरण सिद्धांत कौमुदी पुस्तकम् अस्ति तत्र कथं द्रष्टव्यम् कारकप्रकरणम् अस्ति खलु आम् अस्ति तत् प्राप्तं वा तत् प्राप्तं तत्र सूत्रसङ्ख्या अस्ति इदानीं 589 सूत्रसङ्ख्या आदौ सूत्रसङ्ख्या लिखिता अस्ति खलु आम् सत्यं तदनुसारम् अन्विष्यतु 589 इदानीं सूत्रसङ्ख्या पराजयरसोढः इति सूत्रम् अस्तु पश्यामि तद् दृष्ट्वा पठनीयं तावदेव अस्तु महोदय पश्यामि अन्ये सर्वेषां हस्ते पुस्तकम् आवश्यकं पुस्तकं विना अस्माकं पुरतः किमपि न भवति पुनः स्मरणमपि न भवति अतः अन्तर्जालात् बहुविधपुस्तकानि प्राप्यन्ते व्याख्यानसहितानि केवलं मूलपुस्तकान्यपि प्राप्यन्ते अतः भवन्तः सर्वेपि स्वीकुर्वन्तु यदि कोऽपि क्लेशः अस्ति चेत् सूचयन्तु अहं तत्र गणे लिङ्क् प्रेषयामि पूर्वमेव पुस्तकं प्राप्तं स्यात् इति कृत्वा मया पुस्तकं न प्रेषितं यतोहि प्रथमं पत्रं पूर्वमेव आरब्धमस्ति इति कृत्वा यदि न प्राप्तं सूचयन्तु अन्यथा हस्ते पुस्तकम् आवश्यकं भवतां पुरस्तात् अन्ये अहं पठामि महोदय अवश्यं पराजेरसोढः पराजेः प्रयोगे असह्यो अर्थो अपादानं स्यात् अध्ययनात् पराजायते ग्लायते पराजयते ग्लायते इत्यर्थः असोढः किं शत्रून् पराजयते अभिभवति इत्यर्थः वारणार्थानाम् ईप्सितः प्रवृत्तिविघातो वारणं वारणार्थानां धातूनां प्रयोगे ईप्सितो अर्थो अपादानं स्यात् यवेभ्यो गां वारयति ईप्सितः किं यवेभ्यो गां वारयति क्षेत्रे अन्तर्धौ येनादर्शनम् इच्छति व्यवधाने सति यत् कर्तृकस्य आत्मनो दर्शनस्य अभावम् इच्छति तद् अपादानं स्यात् मातुर्निलीयते कृष्णः अन्तर्धौ किं चोरान् न दिदृक्षते इच्छति ग्रहणं किम् अदर्शनेच्छायां सत्यां सत्यपि दर्शने यथा स्यात् देवदत्तात् यज्ञदत्तो निलीयते आख्यातोपयोगे नियमपूर्वक ठीक अस्तु अग्रे अष्टाध्यायी शाखां यत्र लभ्यते ततः पठामि तत्र सूत्रार्थः अस्ति वा अस्ति पठतु अवश्यम् आख्यातोपयोगे नियमपूर्वक विद्यास्वीकारे वक्ता प्राक् सम्यः स्यात् उपाध्यायादधीते उपयोगे किं नटस्य गाथां शृणोति समीचीनं जनिकर्तुः प्रकृतिः जायमानस्य हेतुः अपादानं स्यात्
ब्रह्मणः प्रजाः प्रजायन्ते। भुवः प्रभवः भवनं भूः भूकर्तुः प्रभवस्तथा हिमवतो गंगा प्रभवति तत्र प्रकाशते इत्यर्थः। समीचीनम्। एतावत्पर्यन्तं जातमस्ति। भुवः प्रभवः भूधातोः प्रयोगे प्रथमप्रकाशनस्थानस्य नाम प्रभवस्य अपादानसंज्ञा भवति। अपादाने पंचमी विभक्तिर्भवति इति हिमवतो गंगा प्रभवति इति उदाहरणं कौमुद्यां दत्तं। गंगा हिमालयात् प्रथमं प्रकाशते। भूलोके भूलोके गंगा कुतः प्रथमवारं प्रकाशते इत्युक्ते हिमालयात् इति उत्तरम्। अतः हिमालयः इति प्रभवः प्रथमप्रकाशनस्थानं गंगायाः। अतः भूधातोः प्रभवति इत्यत्र भूधातुः अस्ति। अतः तस्य प्रयोगे प्रभवस्य प्रथमप्रकाशनस्थानस्य हिमालयस्य अनेन सूत्रेण अपादानसंज्ञा भवति। अपादाने पंचमी। अतः हिमालयात् गंगा प्रभवति। गंगा निर्गच्छति, परन्तु निर्गच्छति इत्यस्य तत्र प्रथमवारं प्रकाशनस्थानम् इति अर्थः विवक्षितः। अतः पृथक् अनेन सूत्रेण अपादानसंज्ञा उक्ता। अग्रे ल्यब्लोपे कर्मण्यधिकरणे च इति सूत्रम्। इति वार्तिकम्। ल्यब्लोपे कर्मण्यधिकरणे च एतद् वार्तिकमस्ति। वररुचेः एतद् वार्तिकम्। प्रासादात् प्रेक्षते आसनात् प्रेक्षते प्रासादमारुह्य आसने उपविश्य प्रेक्षते इत्यर्थः। श्वशुराज्जिह्रेति श्वशुरं वीक्ष्य इत्यर्थः। एतावान् भागः वैयाकरणसिद्धान्तकौमुद्यां वर्तते। ल्यब्लोपे कर्मणि अधिकरणे च। कर्मकारकविषये भवतां ज्ञानमस्ति। अधिकरणकारकम् इत्युक्ते आधारः, आश्रयः। कर्मणि अधिकरणे च ल्यब्लोपे सति। ल्यब्लोपः इत्युक्ते कः? ल्यबन्तस्य लोपः। नाम इदानीम् अत्रैव द्रष्टुं शक्नुमः। आरुह्य, उपविश्य, वीक्ष्य, आगत्य, एवं रूपेण ल्यबन्तस्य शब्दस्य अर्थः भवति, परन्तु शब्दः न भवति। अतः एव ल्यबन्तस्य लोपे इति उक्तम्। ल्यबन्तस्य इत्युक्ते ल्यबन्तार्थस्य सत्वं, ल्यबन्तार्थबोधकशब्दस्य असत्वम् इति तात्पर्यम्। नाम ल्यबन्तरूप अर्थस्य कथनार्थं शब्दः न भवति तत्र, परन्तु ल्यबन्तार्थः यः वर्तते सः तत्र वाक्ये भवति, अर्थः भवति, शब्दः न भवति इति तात्पर्यम्। तस्मिन् समये गम्यमान तदर्थं प्रति, गम्यमान ल्यबन्तार्थं प्रति। यतोहि ल्यबन्तस्य लोपः जातः, ल्यबन्तं तत्र वाक्ये नास्ति, तथापि ल्यबन्तस्य अर्थः गम्यते, भासते। तदर्थं प्रति नाम गम्यमान
कर्मकारकस्य अधिकरणकारकस्य च पंचमी विभक्तिः भवति इति। उदाहरणं पश्यामः, ज्ञायते। प्रासादात् प्रेक्षते इति उक्तम्। प्रेक्षते, अवलोकते, पश्यति इत्यर्थः। प्रासादात्, हर्म्यात्, महल से देखता है इति। प्रासादात् प्रेक्षते, प्रासादात् अवलोकयति इति। प्रासादात् कथम अवलोकयति? महल से कैसे देखता है? आँखों से तो देखता है, नेत्राभ्यां पश्यति। तर्हि प्रासादात् कथम द्रष्टुं शक्नोति इति प्रश्नः भवति। यतः व्यवहारे इदं वाक्यं वर्तते, एवं रूपेण प्रयोगाः सन्ति। महल से देखता है इति, प्रासादात् पश्यति इति। साक्षात् प्रासादात् कथं द्रष्टुं शक्नोति इति यदि वयम् अन्ततो गत्वा विचारयामः, पश्यामः, तर्हि एतत् साक्षात् वाक्यं योग्यं नास्ति। यतोहि प्रासादात् पश्यति इति कथं भवति? नेत्राभ्यां पश्यति इति वक्तुं शक्यते। प्रासादात् प्रेक्षते इति कथम् इति चेत् तत्र ल्यबन्तक्रिया अपि काचित् वर्तते तस्मिन् वाक्ये। ल्यबन्तक्रिया का इत्युक्ते आरुह्य। यतोहि प्रासादात् प्रेक्षते इत्युक्ते तस्य आशयः कः? प्रासादम् आरुह्य अधस्तात् उपरि गत्वा ततः पश्यति, तर्हि सर्वं दृश्यते। अतः प्रासादम् आरुह्य पश्यति, प्रासादम् आरुह्य प्रेक्षते इति। आरुह्य इति कश्चन ल्यबन्तरूपार्थः, नाम ल्यबन्तार्थः, आरोहणरूपार्थः मध्ये वर्तते। प्रासादात् प्रेक्षते इति अनयोर्मध्ये ल्यबन्तरूपार्थः, आरोहणरूपार्थः तत्र विद्यते। तदा ल्यबन्तरूपार्थस्य कर्म किं भवति? प्रासादं, तदेव खलु। प्रासादम् आरुह्य नाम प्रथमं प्रासादम् आरोहति, अनन्तरं ततः पश्यति इति तत्र वाक्यद्वयं वर्तते। परन्तु इदानीं वाक्यद्वयमपि मिलित्वा एकमेव वाक्यं कृतमस्ति। प्रासादात् प्रेक्षते राजा, राजा प्रासादात् प्रेक्षते इत्युक्ते राजा प्रथमं प्रासादम् आरोहति, अनन्तरम् आरुह्य अवलोकयति, पश्यति, सर्वं परिसरं पश्यति इति तात्पर्यं। ग्रामादिकं पश्यति। तर्हि प्रासादात् प्रेक्षते इति प्रेक्षणक्रियायां प्रासादशब्दार्थस्य साक्षात् सम्बन्धः नास्ति, अपितु मध्ये आरोहणक्रिया काचिद् वर्तते। आरोहणक्रियायाः यत् कर्म वर्तते तस्य अनेन वार्तिकेन पंचमी विभक्तिः भवति। आरोहणरूपक्रियायाः यत् कर्म ल्यबन्त तदर्थ गम्यमान तदर्थं प्रति इति उक्तं। गम्यमान तदर्थं प्रति कर्मणि नाम आरोहणरूपार्थं प्रति यत् कर्म इत्युक्ते आरोहणक्रियायाः यत् कर्म तस्य अनेन वार्तिकेन पंचमी विभक्तिर्भवति। अतः प्रासादात् प्रेक्षते इति रूपं भवति। एवमेव आसनात् प्रेक्षते इति द्वितीयम् उदाहरणम्। कुर्सी से देखता है। अयं प्रयोगः अपि कथम्? आसनात् प्रेक्षते। आसन से कैसे देखता है? कुर्सी से कैसे देखता है? आसनात् कथं पश्यति इति चेत् आसने उपविश्य पश्यति इत्यर्थः। नाटकादिकं पश्यन् वर्तते, तर्हि आसनात् पश्यति इत्युक्ते आसने उपविश्य पश्यति।
अत्रापि उपविश्य इति ल्यबन्तशब्दः वर्तते, परन्तु आसनात् प्रेक्ष्यते इति वाक्ये ल्यबन्तशब्दः नास्ति, परन्तु ल्यबन्तरूपार्थः तत्र वर्तते। अतः उपवेशनक्रियायाः अधिकरणम् अत्र आसनम्, यतोहि आसनम् इति आश्रयः, आधारः, अतः अधिकरणं भवति। अतः उपविश्य इति ल्यबन्तक्रियायाः आधारस्य अधिकरणस्य आसनशब्दस्य अत्र अनेन वार्तिकेन पञ्चमी विभक्तिः भवति, आसनात् प्रेक्ष्यते इति वाक्यं भवति। अतः प्रासादात् प्रेक्ष्यते, आसनात् प्रेक्ष्यते इत्युक्ते प्रेक्षणक्रियायाम् अनयोः साक्षात् सम्बन्धः नास्ति, परन्तु तत्र ल्यबन्तरूपक्रिया काचित् मध्ये वर्तते, तस्याः क्रियायाः प्रासादः इति कर्मपदम्, आसनादिति अधिकरणपदम्। अतः कर्मण्यधिकरणे च इति उक्तं वार्तिके, कर्मकारकस्य अपादान पञ्चमी भवति, एवं अधिकरणकारकस्यापि पञ्चमी भक्तिर्भवति इति तात्पर्यम्। एवमेव तृतीयमपि उदाहरणं तत्र प्रदत्तं। श्वशुराज्जिह्रेति, जिह्रेति इत्युक्ते लज्जते। श्वशुरात् ससुर से लाज होती है इति तस्य वाक्यस्य अर्थः। तर्हि कथं ससुर से लज्जा होती है, तो एतद् वाक्यं कथं भवति इति चेत् श्वशुरं वीक्ष्य, श्वशुरं दृष्ट्वा लज्जते, स्नुषा इति तात्पर्यम्। श्वशुरं दृष्ट्वा, अत्र वीक्ष्य इति ल्यबन्तक्रिया वर्तते, परन्तु श्वशुराज्जिह्रेति इति वाक्ये नास्ति। अतः ल्यबन्तरूपक्रियायाः लोपः जातः। लोपे सति लोपः जातः चेदपि तदर्थः अस्ति एव, अर्थस्य लोपः न जातः, केवलं शब्दस्य। अतः गम्यमान तदर्थं प्रति, वीक्षणरूपार्थं प्रति कर्मणः वा अधिकरणस्य वा पञ्चमी विभक्तिर्भवति। अतः श्वशुरात् इति रूपं भवति। श्वशुरात् जिह्रेति इत्युक्ते श्वशुरं वीक्ष्य जिह्रेति इति तात्पर्यम्। एवमेव कानिचन उदाहरणानि द्रष्टुं शक्नुमः। नन्दनः वृक्षात् पश्यति, क्रीडां पश्यन् वर्तते, क्रीडाङ्गणे स्थलं नास्ति, तर्हि बहिः वृक्षः वर्तते, तर्हि वृक्षमारुह्य पश्यति। वयं यदा वर्ल्ड कप इत्यादिकं भवति तदा पश्यामः, तत्र वृक्षेभ्यः अपि जनाः पश्यन्ति। तर्हि वृक्षात् पश्यति इति कथं? पेड़ से कैसे देखता है? तो पेड़ में बैठकर इत्यर्थः। वृक्षम् आरुह्य पश्यति। एवमेव बालकः आसन्दात् वीक्षते, आसन्दे उपविश्य इत्यर्थः। यात्रिकः यानात् अवलोकयति, गाड़ी में जाते जाते हम देखते देखते जाते। तर्हि यात्रिकः याने उपविश्य आपणादिकम् अवलोकयन् गच्छति। अतः यानात् अवलोकयति इत्युक्ते याने उपविश्य अवलोकयति। मुख्यमंत्री विमानात् समीक्षते, मुख्यमंत्री विमाने उपविश्य यदा प्रवाहो भवति तदा मुख्यमन्त्र्यादयः किं कुर्वन्ति? विमाने उपविश्य समीक्षणं कुर्वन्ति, प्रवाहसमीक्षणं कुर्वन्ति। कथम् इति चेत् विमानात्। विमानात् समीक्षणं कथम् इत्युक्ते विमाने उपविश्य नेत्राभ्यामेव अवलोकयति, परन्तु तत्र विमाने उपविश्य इत्यर्थः। तस्य स्थाने विमानात् इति प्रयोगः। विमाने उपविश्य, याने उपविश्य, आसन्दे उपविश्य, वृक्षम् आरुह्य, एवं रूपेण द्वयोः पदयोः स्थाने एकं पदम् इदानीं पर्याप्तम् इति तात्पर्यम्। अतः यानाद् अवलोकयति इत्युक्ते याने उपविश्य अवलोकयति इत्येव अर्थः। तत्र उपविश्य
आरुह्य एवं रूपेण ल्यबन्तक्रियारूपार्थः वर्तते। तस्य ल्यबन्तरूपार्थस्य कर्म अथवा अधिकरणं यद्वर्तते तस्य पञ्चमी विभक्तिः अनेन वार्तिकेन विधीयते इति तात्पर्यम्। अत्र कापि जिज्ञासा अस्ति चेत् प्रष्टुं शक्नुवन्ति एकः प्रश्नः वार्तिकस्य विषये। ये प्रासादात् पश्यति हा प्रासादात् पश्यति इति आसीत्। हा प्रासादात् पश्यति इति आसीत् वा? हा तथा प्रयोगः भवति अवश्यं। प्रासादात् प्रेक्ष्यते। प्रासादात् प्रेक्ष्यते। अत्र वयं प्रासादम् आरुह्य पश्यामि चेत् अपि प्रासादात् प्रेक्ष्यते, अथवा प्रासादे उपविश्य अपि वातायनद्वारा द्रष्टुं शक्नोमि। तत्रापि प्रासादात् प्रेक्ष्यते इति वक्तुं शक्यते। प्रासादे उपविश्य इति चेत् यतोहि अन्तः उपविश्य पश्यामः खलु, अन्तः उपविश्य पश्यामः, अतः प्रासादम् आरुह्य इति प्रयोगः क्रियते। प्रासादे उपविश्य इत्यपि भवेत् अवश्यम्। अस्तु, द्वितीयम् एतत् वार्तिकं अपादानस्य विषये नास्ति। अपादानम् अत्र न भवति अस्ति चेत् पञ्चमी इति विभक्ति प्रकरणं। विभक्ति एव सत्यं। अस्तु, अपादानम् अत्र नास्ति। अस्ति, पञ्चमी विभक्तिरपि अस्ति। नाम अस्मिन् प्रकरणे आहत्य अपादानप्रकरणे विषयद्वयम्। एकं तु अपादानकारकम् उक्त्वा पञ्चमी, अनन्तरं साक्षात् पञ्चमी। केवलं अपादानं नास्ति, कर्मकारकम् आवश्यकम्, अधिकरणकारकम् आवश्यकं, तावदेव। अस्तु, यतोहि कर्मण्यधिकरणे च इति उक्तं खलु, तथा। अस्तु, कर्मकारकम् अस्ति चेत् पञ्चमी, अधिकरणकारकम् अस्ति चेत् पञ्चमी इति साक्षात् विभक्तिः उक्ता, अपादानकारकं न उक्तम् अत्र। अतः अपादान अधिकारे एतद् नास्ति वार्तिकं, पञ्चमी विभक्ति विषये वर्तते। अस्तु, एवं समीचीनम्। अग्रे अन्येषां जिज्ञासा अस्ति? अवगतं वा? सर्वे प्रासादम् आरूढाः अथवा आसने उपविष्टाः अथवा निद्रिताः सन्ति खलु? ओके, सर्वे गृहात् शृणुमः महोदय। गृहात् शृण्वन्ति। गृहम् आरुह्य वा उपविश्य वा? उपविश्य, गृहे उपविश्य। ओके, समीचीनं। गृहे उपविश्य शृण्वन्ति, समीचीनम्। आसन्दे उपविश्य शृणोमि। आसन्दात् शृणोति। आसन्दात्। उत्तमम्। एवमेव बहूनि उदाहरणानि वक्तुं शक्यन्ते। केवलं पुस्तके यद्वर्तते तदेव उदाहरणम् इति नास्ति, अन्यान्यपि उदाहरणानि एवं चिन्तनीयानि। तदा एव समये वयं प्रयोगं कर्तुं शक्नुमः। केवलं पुस्तकस्थमेव उदाहरणं नास्ति, अपि तु आसन्दात् एव वक्तव्यं वा? आसन्दे न वक्तव्यं वा? आसन्दे उपविश्य पश्यति इति वक्तुं शक्यते, आसन्दे पश्यति इति वक्तुं न शक्यते। पञ्चमी विभक्ति प्रयोगः। आसन्दात् आसन्दे उपविश्य इति शब्दद्वयस्य स्थाने आसन्दात् इति पर्याप्तम्। अनेन वार्तिकेन तदेव उच्यते। आसन्दे पश्यति इति न भवति। आसन्दे पश्यति चेत् किं पश्यति? आसन्दे
वर्णं पश्यति वा, कीटं पश्यति वा, अथवा उपविष्टं जनं पश्यति वा इति पुनः अपरः प्रश्नः भवति। परन्तु सः अस्य विषयस्य अस्य वार्तिकस्य विषयः न भवति। यतोहि लेबन्तम् आवश्यकं, लेबन्तरूपार्थः आवश्यकः। उपविश्य, आरुह्य, वीक्ष्य एवं रूपेण लेबन्तरूपार्थः आवश्यकः। लेबन्तशब्दस्य प्रयोगः नास्ति, परन्तु अर्थः अस्ति। वयं व्यवहारेपि बहुधा प्रयोगं कुर्मः, सर्वत्र शब्दः न भवति, परन्तु एकः शब्दः अपरम् अर्थमपि बोधयति। यथा इदानीं रामः आगच्छति इति केवलं वदामः चेत् तर्हि अनन्तरं प्रश्नः भवति खलु, रामः कुतः आगच्छति, कथम् आगच्छति। अतः एकेन शब्देन बहवः प्रश्नाः, आकाङ्क्षाः अवश्यं भवन्ति। तद्वत् नाम शब्दः नास्ति चेदपि तत्र अर्थः भासते, कोऽपि अर्थः, अयमेव अर्थः इति नास्ति, कोऽपि अर्थः, योग्यः अर्थः, अनुकूलः अर्थः अवश्यं तत्र भवति। तथैव अस्य वार्तिकस्यापि विषयः, नाम लेबन्तरूपा। धन्यवादः महोदय। एवम्, अतः लेबन्तरूपार्थः अत्र वर्तते, सः शब्दः नास्ति तावदेव। तादृशसन्दर्भे एव अस्य वार्तिकस्य उपयोगः। यथा इदानीं बहवः प्रयोगाः अस्माभिः श्रुताः, गृहात् शृणोमि, आसन्दात् शृणोमि, एतादृशप्रयोगाः साधवः, परन्तु नियमाः अस्माभिः ज्ञातव्याः। नो चेत् अरे एवं कथं प्रयोगं करोति अयम् इति कश्चन पृच्छेत्, परन्तु नियमः अस्ति, अत्र अस्य वाक्यस्य एवम् अर्थः इति वदामश्चेत्, वार्तिकम् उक्त्वा, नियमम् उक्त्वा यदि वदामः तर्हि अत्यन्तं साधु भवति, अत्यन्तं योग्यं वाक्यं भवति। अत एव एवं रूपेण क्रमशः नियमः अस्माभिः अवगन्तव्यः। द्वितीयः विषयः इदानीं गम्यमानापि क्रिया कारकविभक्तीनां निमित्तम्। इदं वार्तिकं तृतीयाविभक्तिप्रकरणेपि पुनः आयाति। गम्यमानापि क्रिया कारकविभक्तीनां प्रयोजिका इति तत्र अपि आगच्छति, अत्रापि वर्तते। इदानीं केवलं श्रूयमाणा क्रिया एव भवेत् इति नास्ति। नाम रामः ग्रामं गच्छति, पठति, हसति, लिखति, एवं रूपेण तत्र क्रियापदम् अथवा क्रिया अवश्यं भवेत् इति नास्ति। क्रिया गम्यते चेदपि पर्याप्तं, श्रूयते चेदेव भवति इति नास्ति नियमः। इदानीं ग्रामं केवलं ग्रामम् इति वदामः, पाठम् इति वदामः, हस्तेन इति वदामः, तर्हि हस्तेन लिखति, हस्तेन कार्यं करोति, हस्तेन ताडयति, एवं रूपेण काचित् क्रिया तत्र अवश्यं भवत्येव। अतः क्रियां विना कारकं नास्ति। कारकम् इत्युक्ते एव क्रियाजनकं कारकं। कापि क्रिया नास्ति चेत् अस्ति, भवति, विद्यते इति सामान्यक्रिया सर्वत्र अस्ति। नास्ति इत्यत्रापि अस्ति, क्रिया अस्ति। कार्यं करोति, कार्यम् अस्ति, क्रियापदं नास्ति इति न भवत्येव, परन्तु तस्य प्रयोगः सर्वदा करणीयः एव इति नियमः नास्ति। तत्र काचित् क्रियापि अवश्यं गम्यते, भासते, तां क्रियाम् आदाय अपि कारकविभक्तिः वक्तुं शक्यते इति दर्शयितुम् एतद् वार्तिकम् उक्तवान्। गम्यमानापि क्रिया कारकविभक्तीनां प्रयोजनं भवति, निमित्तं भवति, कारणं भवति इति। कस्मात् त्वं नद्याः इति उदाहरणं व्यवहारे अस्ति। गम्यमानक्रियाम् आधृत्य अत्र कारकविभक्तिः विधीयते। उदाहरणार्थं कस्मात् त्वम् इति वर्तते। प्रश्नः त्वं कस्मात् इति सम्पूर्णं वाक्यं सः न वदति। कस्मात् त्वं, कुतो भवान् इति वयं प्रयोगं शृणुमः। तर्हि तत्र कस्मात् त्वम् इत्युक्ते
कस्मात् त्वम् आगतोऽसि इति क्रिया वर्तते, परन्तु क्रियावाचकस्य शब्दस्य प्रयोगः तत्र नास्ति, शब्दस्य प्रयोगः तत्र नास्ति, परन्तु काचित् क्रिया तत्र अवश्यं वर्तते एव। कस्मात् त्वम् इत्युक्ते तस्य आशयः कः? कस्मात् त्वम् आगतोऽसि, आप कहाँ से आए हो इत्येव, कहाँ से आ रहे हो। एवमेव कश्चित् प्रश्नः क्रियायामेव परिपूर्णतां भजते। अत्र का क्रिया इति चेत् आगतः असि, कस्मात् त्वम् आगतः इति आगमनक्रिया तत्र गम्यते, न तु श्रूयते। श्रूयते इत्युक्ते साक्षात् तत्र नास्ति, न तु दृश्यते इत्यर्थः। शब्दः खलु, अतः शब्दः नाम श्रूयते इति, परन्तु पीपीटी अस्ति इति कृत्वा न दृश्यते इति अपि वक्तुं शक्नुमः। कस्मात् त्वम् इति अस्ति, अग्रे दृश्यते इति क्रियापदं नास्ति, नाम आगतः इति क्रियापदं न दृश्यते। एवमेव कस्मात् त्वम् इति वदामश्चेत् आगतोऽसि इति क्रिया न श्रूयते, परन्तु गम्यते। गम्यमाना क्रिया, प्रतीयमाना क्रिया काचित् अवश्यं भवति, तां क्रियामादाय अत्र कारकविभक्तिः वक्तुं शक्यते। नाम एवमेव धूमपाय्यापादानम् इति यः विषयः उक्तः, तेन अत्र अपादानसंज्ञा वक्तुं शक्यते। नाम विभागः यत्र भासते, कस्मात् त्वम् आगतः इति चेत् द्वयोः विभागः अस्ति। यस्मात् प्रदेशात् सः आगतो वर्तते, तस्मात् तस्य प्रदेशस्य अस्य जनस्य च विभागः अस्ति एव, परन्तु श्रूयमाणा क्रिया नास्ति इति कृत्वा अनेन वार्तिकेन गम्यमाना क्रिया अस्ति चेदपि भवति इति उक्तवान्। अयमेव विशेषः। अत्र गम्यमानक्रिया का इत्युक्ते आगमनक्रिया। प्रश्नः कः? अपादानयोग्यं पदं किम् इति चेत् कस्मात्। अतः कस्मात् इति शब्दस्य नाम प्रदेशवाचकस्य अवधिवाचकस्य अपादानसंज्ञा भवति, अपादाने पंचमी भवति इति स एव विषयः। परन्तु गम्यमानत्वम् इति रूपः अर्थः अनेन वार्तिकेन बोध्यते। गम्यमानापि क्रिया कारकविभक्तीनां प्रयोजिका भवति। अतः कस्मात् त्वम् इति कथनेपि आगतोऽसि इति क्रिया अवश्यं गम्यते, अथवा काचित् क्रिया आयातः असि इति वा एवं काचित् क्रिया अवश्यं तत्र गम्यते। तां क्रियामादाय अपादानसंज्ञा विधीयते, अपादाने पंचमी। अतः नद्याः इति अपादानं पंचमी च। यतोहि उत्तरं तत् कस्मात् त्वम् आगतोऽसि इति प्रश्ने नद्याः नदीतः अहम् आगतः इति उत्तरं। नदीतः नद्याः इति पंचमी, तत्र नदी इति अवधिवाचकः शब्दः। अतः अनेन वार्तिकेन गम्यमानागमनक्रियां स्वीकृत्य नदीशब्दस्य अपादानसंज्ञा विधीयते। यतः अवधिभूतः शब्दः स एव, नदी एव। अतः तस्य अनेन एतद्वार्तिकानुसारं गम्यमानक्रियामादाय अपादानसंज्ञा विधीयते इति तात्पर्यम्। एवमेव अन्यान्यपि अन्येपि प्रयोगाः सन्ति। यथा कुतो भवान् इति वर्तते। कुतः भवान् आगतः इति तात्पर्यं। तर्हि उत्तरं विद्यालयात्। अतः विद्यालयः कुतः इति प्रश्नोत्तरयोः एतद्वार्तिकानुसारं आगमनक्रियां वा काञ्चित् क्रियां वा गम्यमानाम् आश्रित्य अपादानसंज्ञा भवति, अपादाने पंचमी। अतः कुतः भवान् भारतात्, तस्मात् भवान् आगपुरात्, तस्मात् भवान् तिरुपतेः। एवं रूपेण बहूनि उदाहरणानि वक्तुं शक्यन्ते। सर्वत्र क्रियायाः अथवा क्रियापदस्य प्रयोगः करणीयः एव इति नियमः नास्ति। गम्यमाना अपि काचित् क्रिया अवश्यं भवति। तत्र वाक्यपदीयेपि उक्तं निर्दिष्टविषयं किञ्चित् उपात्तविषयं तथा
अपेक्षितक्रियञ्चेति त्रिधापादानमुच्यते इति भर्तृहरेः काचित् कारिका अस्ति। निर्दिष्टविषयं किञ्चित् उपात्तविषयं तथा अपेक्षितक्रियञ्चेति त्रिधापादानमुच्यते। अपेक्षितक्रिया इति अस्य उदाहरणं भवति। या क्रिया अपेक्षिता तां क्रियाम् ऊहित्वा वयम् अपादानं संज्ञां कर्तुं शक्नुमः। तस्मिन् वाक्ये योग्या या क्रिया तां क्रियां स्वीकृत्य अपादानत्वं वक्तुं शक्यते इति तात्पर्यम्। अतः अपेक्षितक्रियञ्चेति त्रिधापादानमुच्यते इति अपादानत्रयमस्ति। निर्दिष्टविषयम् इत्युक्ते यथा वृक्षात् पर्णं पतति इति निर्दिष्टविषयं, तत्र क्रिया निर्दिष्टा वर्तते, साक्षात् वर्तते, अतः तादृशम् अपादानं निर्दिष्टविषयं भवति। उपात्तविषयं तथा इत्युक्ते बलाहकात् विद्योतते विद्युत् इति। बलाहकात् मेघात् विद्युत् उत्पद्यते। मेघात् कथं विद्युत् उत्पद्यते इत्युक्ते मेघात् निस्सृत्य विद्युत् विद्योतते इति। तत्र निस्सरणक्रियापि वर्तते अन्तः। यथा जीवति इत्युक्ते प्राणान् धारयति इति, जीवधातोः प्राणान् धारयति इति अर्थः। प्राणान् धारय, जीवति इति धातुः अकर्मकः, परन्तु प्राणान् धारयति इति तस्य धातोः अर्थः। नाम जीवधातौ एव प्राणान् धारयति इति कर्मरूपार्थः अन्तर्निहितः। तद्वत् विद्योतते इत्यत्र निस्सरणाङ्गे विद्योत तत्र विद्युतिर्वर्तते इति अत्र भूषणसारे वर्तते। निस्सरणरूपार्थम् अन्तः संस्थाप्य विद्योतते इति क्रियापदस्य प्रयोगः इति तात्पर्यम्। अतः बलाहकात् विद्योतते विद्युत् इत्युक्ते नाम बादल से बिजली प्रकाशित होती है। बादल से बिजली साक्षात कैसे प्रकाशित होती है? तो बादल से निकलकर बिजली प्रकाशित होती है एवं वक्तव्यं। तर्हि तत्र उपात्तविषयः नाम अन्तर्निहितः कश्चन विषयः वर्तते, निस्सरणरूपः अर्थः। तम् अर्थं धातुः अन्तः संस्थाप्य अर्थं बोधयति। निस्सरणरूपार्थं योजयित्वा प्रकाशनरूपार्थं बोधयति विद्योतते इति क्रियापदम्। तत् द्वितीयम्। एतत् अपेक्षितक्रियञ्चेति तृतीयम् इति। एवं रूपेण अपादानत्रयं भूषणसारे प्रतिपादितं। तत्र अतः अपेक्षितक्रियम् अपादानमपि भवति इति सन्दर्भः आगतः, अतः तां कारिकाम् उक्तवान्। एवं एकः संशयः। अवश्यम्। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन इत्यत्र अपादानकारकं भवति वा? तत्र अग्रे आगमिष्यति तस्मिन् विषये। अस्तु महोदय। तस्मात् इत्युक्ते तेन कारणेन इत्यर्थः। तत्र अग्रे विभाषा हेतावस्त्रियाम् इति अग्रे अगुणे विभाषा गुणे स्त्रियाम् इति अग्रे सूत्रमायाति। अगुणे हेतुवाचकः शब्दः अस्ति चेत् तस्य शब्दस्यापि पंचमी विभक्तिर्विधीयते इति। हेतुशब्दस्य तृतीयापि अस्ति हेतौ इति, हेतुशब्दस्य पंचमी अपि वर्तते। अतः तस्मात् इत्युक्ते तेन कारणेन इत्यर्थः, तस्मात् कारणात् इत्यर्थः। धन्यवादः महोदय। तस्मात् कारुण्यभावेन, तस्मात् इति अल्पविरामः, कारुण्यभावेन रक्ष रक्ष इत्यादिकम्। अतः तत्र विभाषागुणे स्त्रियाम् इति अग्रे आगमिष्यति, तदा पुनः इतोपि वदामि। तस्य सूत्रस्य बहूनि उदाहरणानि सन्ति व्यवहारे। इतोपि
अतः सर्वत्रापि कारकप्रकरणे गम्यमाना काचित् क्रिया भवति, तां क्रियाम् आधृत्य योग्या काचित् विभक्तिर्भवति। नाम अपादानं वा सम्प्रदानं वा यत्किमपि तदाधृत्य कारकं भवति, कारके विभक्तिः। यत् कारकम् उक्तं तत्कारकनिमित्तं या विभक्तिः उक्ता सा विभक्तिः भवति इति तात्पर्यं। सर्वत्रापि एवमेव। यत्र एतादृशसन्दर्भः वर्तते, साक्षात् भवान् कस्मात् प्रदेशात् आगतवान् इति साक्षात् पृच्छति, तत्र तु क्रिया श्रूयते एव, अतः तत्र तु साक्षात् ध्रुवोपायपादानमिति भवति। परन्तु यत्र क्रियापदं साक्षात् नास्ति तत्र एतस्य वार्तिकस्य साहाय्यं स्वीकृत्य अपादानं वक्तव्यम् इति तात्पर्यम्। अतः एव एतद्वार्तिकम् उक्तं। यत्र साक्षात् क्रिया नास्ति इत्युक्ते क्रियापदस्य प्रयोगो नास्ति, तत्र अस्य वार्तिकस्य साहाय्यं स्वीकृत्य, नाम ध्रुवोपायपादानम् इति सूत्रस्यैव प्रपञ्चभूतम् इदं वार्तिकं, नाम विस्तृतभूतम् इदं वार्तिकं। ध्रुवोपायपादानम् इत्यत्रैव एतादृश बहवः विषयाः सन्ति, परन्तु केवलं ध्रुवम् अपायपादानम् इति पदत्रयेण एते विषयाः कथं ज्ञायन्ते इति प्रश्नस्य उत्तरमेतत्। एतादृशसूत्राणि वार्तिकानि। अतः बौद्धिकम् अपादानं स्वीकृत्य कानिचन सूत्राणि तिरस्कृतानि महाभाष्ये। एवं रूपेण अपेक्षितक्रियम् आदाय अपादानत्वमिति ध्रुवोपायि इत्यनेनैव वक्तुं शक्यते। परन्तु एतादृशसूत्राणि अथवा वार्तिकानि ध्रुवोपायि अपादानमिति सूत्रस्य व्यापकतां विस्तारं बोधयन्ति तावदेव। नो चेत् एतादृशविषयान् वयम् अवगन्तुं साक्षात् न शक्नुमः। अतः एतादृशवार्तिकान्यपि सूत्रस्य स्पष्टीकरणाय तत्र वररुचिना अथवा कात्यायनेन रचितानि सन्ति। तेन स्पष्टता भवति इतोपि तावदेव। अतः अस्माकं बुद्धेः सामर्थ्यानुसारम् एते विषयाः विस्तृतरूपेण अवगन्तव्याः। यदि एतादृशसूत्राणि अथवा वार्तिकानि न स्युः तर्हि एकेन सूत्रेण एतत् सर्वम् अवगन्तुम् अस्माकं सामर्थ्यं न भवति। तदर्थम् एषः प्रपञ्चः नाम विस्तारः इत्यर्थः। अग्रे अर्थात् इदं वार्तिकं नास्ति चेत् अन्यविभक्तिः न भवितुमर्हति किल महोदय? केवलम् अस्माकं विस्तरणार्थं नाम स्पष्टीकर्तुम् इदं वार्तिकं। नाम गम्यमाना क्रिया अस्ति, साक्षात् क्रिया नास्ति, तर्हि किं कारकं भवति, का विभक्तिर्भवति इति प्रश्नस्य उत्तरं तावदेव। इदानीं वार्तिकं नास्ति इति चिन्तयतु, तर्हि वयं किं चिन्तयामः? ध्रुवोपाय अपादानम्, अपायः विश्लेषः साध्यः ध्रुवम् अवधिभूतम् इत्यादिकम् अवगत्य, तर्हि ग्रामादायाति आयाति इति क्रियापदमस्ति, तर्हि तत्सादृश्यात् क्रियापदम् अस्ति चेदेव कारकं अपादानकारकं भवति, तदा एव पञ्चमी भक्तिर्भवति इति अस्माकं भ्रमः स्यात्। तावत्पर्यन्तमेव अस्माकं ज्ञानं स्यात्। गम्यमानापि काचित् क्रिया अस्ति चेदपि अपादानं भवति इति विषयं वयं कदाचित् न चिन्तयामः। तद्वक्तुं तत् स्पष्टीकर्तुमेव एतद्वार्तिकम्। क्रियाजनकत्वम् एव कारकम् इति सत्यम्। अतः विवरणं तत्र क्रिया एव नास्ति इति वयं यदि एवमेवं तदेव क्रिया साक्षात् नास्ति खलु, न दृश्यते। का क्रिया इत्यपि नास्ति। काचित् क्रियां ऊहित्वा अध्याहृत्य वा कर्तुं शक्नुमो वा न वा इत्यपि वयं न जानीमः। यतोहि सूत्रं तावत् साक्षात् वर्तते। तर्हि वृक्षात् पर्णं पतति इत्यादिषु एव अस्माकं बुद्धिः प्रवर्तेत। अग्रे नाम गम्यमानक्रियायामपि कारकं भवति इति बुद्धिः अस्माकं न प्रवर्तेत। तद्वक्तुमेव एतादृशवार्तिकानि अथवा सूत्राणि अवश्यम्। महोदय, अवधिभूतम् इति नाम
किम् अर्थः? बार्डर् इति चिन्तयतु, सीमाप्रदेशः। सीमाप्रदेशः। इदानीं वृक्षः पर्णं पतति चेत् कुतः पतति इति तु आवश्यकं खलु। तस्य आरम्भः कुतः, पतनक्रियायां कुतश्चित् आरम्भः भवेत्। इदानीं भित्तेः पतति चेत् तत्र भित्तेः उपरि भागो वा मध्यभागो वा इति क्वचित् बार्डर् भवति, सीमा भवति। तद्वत् अवधिः इत्युक्ते ततः इत्यर्थः। ततः तस्मात् स्थानात्, कस्मात् स्थानात् इत्यस्य उत्तरं तत्, तदेव अवधिभूतमिति। ध्रुवम् इत्यस्यैव तद् व्याख्यानम्। धन्यवादः। अग्रे अन्येषां प्रश्नः अस्ति? एकः प्रश्नः महोदय। नदी इति एकम् उदाहरणं भवता दत्तं, तत् वक्तुं शक्यते? नदीतः इति, नद्याः इति पञ्चम्यामपि अस्ति षष्ठ्यामपि अस्ति, यतः नदीतः इति मया उक्तं। नदीतः आगतवान्। अत्र साक्षात् नदी समीपे एव अहम् अस्मि। सः नदी इत्युक्ते वयं किं चिन्तयामः? नदी इत्युक्ते जलं, तत् नदी समीपे एव अहं समीपे वा दूरे वा चिन्ता नास्ति। कश्चित् इदानीं मम गृहम् आगतः, तर्हि अहं पृच्छामि कस्मात् त्वं, नाम कुतः भवान् आगतः इति अहं पृच्छामि तस्मिन् आशये। तर्हि सः वदति अहम् इदानीं नदीं गतवान् आसं स्नानार्थं, तर्हि नदीतः आगतवान् इति, नद्याः आगतवान् इति तात्पर्यं। समीपे वा दूरे वा चिन्ता नास्ति। नदीतः इत्युक्ते अहं साक्षात् नदीतः नास्ति, जलं नदीतः इत्युक्ते नदी नाम जलरूपा एव खलु, जलादेव, जलरूपा एव, अथवा तटादपि भवितुमर्हति। तटादपि जलात् वा तटात् वा भवितुमर्हति अवश्यम्। एवमेव। अन्ये? देविका, लक्ष्मी? आम् अवगतं महोदय। अवगतं वा? आम् अवगतं। सर्वम् अवगतं, किञ्चित् अवगतं? न हि सर्वम् अवगतं। सर्वम् अवगतं, सन्देहः नास्ति? न सन्देहः नास्ति। राधा? अवगतं महोदय, अवगतं। सन्देहः नास्ति। सन्देहः नास्ति? नास्ति महोदय, धन्यवादः। सर्वम् अवगतं चेदपि सन्देहः न भवति, किमपि न अवगतं चेदपि सन्देहः न भवति इति सन्देहस्य द्वैविध्यमस्ति। अतः पृष्टवान्। सर्वम् अवगतं चेत् सम्यक्, किञ्चित् अवगतं चेदपि सन्देहो भवति, किमपि न अवगतं चेदपि सन्देहः न भवति खलु? न अवगतं स्पष्टतया। अस्तु, समीचीनम्। अग्रे वारं वारं पठनीयं। सत्यम्, अतएव अभ्यासः तद् न्यूनम् अस्ति। सत्यम्, अधिकः करणीयः। विद्यामभ्यसनेनैव प्रसादयितुमर्हसि इति रघुवंशे वर्तते। विद्यामभ्यसनेनैव प्रसादयितुमर्हसि इति वसिष्ठः नन्दिनीं प्रति दिलीपं प्रति वदति। दिलीपस्य सन्तानं नासीत्, अतः नन्दिन्याः सेवया सन्तानं प्राप्यते इति तत्र दिलीपस्य कश्चन शापः आसीत् सुरभेः कामधेन्वाः, मम सन्तानस्य सेवां विना भवते सन्तानं न भवति इति। तर्हि सः वसिष्ठः उपदिशति, सः दिव्यदृष्ट्या दृष्टवान् दिलीपस्य किमर्थं सन्तानं नास्ति एतावत् पर्यन्तं। तर्हि सः शापस्य वृत्तान्तं दिव्यदृष्ट्या दृष्टवान् वसिष्ठः। दृष्ट्वा उक्तवान्, नन्दिन्याः सेवा करणीया, यतोहि भवान् नन्दिन्याः या माता आसीत् सुरभिः तस्याः निन्दां कृतवान्। यतोहि
पूज्यपूजा व्यतिक्रमः जातः इति। ये पूजनीयाः भवन्ति तेषां यदि पूजा न क्रियते तर्हि अस्माकं मङ्गलस्य अवरोधो भवति इति। तत्र कारणम् एतदेव सञ्जातं। दिलीपः सुरभेः नन्दिन्याः मातुः कामधेन्वाः प्रदक्षिणां न कृतवान्, नाम नमस्कारं न कृतवान्। तत्र कारणं भिन्नमासीत्। नाम शब्देन तत्र साक्षात् सः स्वर्गात् भुवं प्रति आगन्तुकामः, तत्र गङ्गायां क्रीडितुकामानां गजानां शब्दात् तेन शापोऽपि न श्रुतः। अतः सः सन्तानाभावस्य कारणं न ज्ञातवान्। तर्हि वसिष्ठः दिव्यदृष्ट्या एतत् सर्वम् अवलोक्य उक्तवान्, भवता दिलीपेन नन्दिन्याः सेवा करणीया। सेवा कथं करणीया? तर्हि तत्र बहु प्रकारान् उक्तवान्। सा यथा व्यवहरति तथा भवता व्यवहर्तव्यं। सा तिष्ठति चेत् भवता अपि स्थातव्यं। सा जलं पिबति चेत् भवता अपि जलं पातव्यम्। एवं रूपेण वसिष्ठः बहुधा उपदिष्टवान्। तर्हि एवं रूपेण यदि क्रियते तर्हि सा अवश्यं प्रसन्ना भवति। यथा इति तद् सन्दर्भः। यथा अभ्यासेन विद्या प्रसन्ना भवति। अभ्यासेन विद्या प्रसन्ना भवति। सरस्वती कथं प्रसन्ना भवति? सरस्वत्याः पूजनेन सा प्रसन्ना न भवति। सरस्वत्याः आराधनेन केवलं सा प्रसन्ना न भवति। सरस्वती इत्युक्ते एवं शब्दरूपा वाणी। तर्हि वारं वारम् अभ्यासः क्रियते चेत् सरस्वत्याः आराधना कृता इत्यर्थः। अतः यथा अभ्यासेन विद्या सरस्वती प्रसादयितुं सन्तोषयितुं योग्या, तथैव नन्दिनी अपि एवमेव प्रसादयितुं योग्या। नाम वारं वारं सेवया सा सन्तोषयितुं योग्या इति तत्र एकम् उपमानं। यतोहि उपमा कालिदासस्य। कालिदासः उपमा प्रियः, उपमा एव प्रधानम् वर्तते। अतः एवं रूपेण उपमया सः तत्र कथयति। तथैव अत्र सर्वेषामपि, न केवलं भवताम् अस्माकमपि अभ्यासः, वारं वारम् अभ्यासः। अभ्यासेन विद्या नाम सरस्वती प्रसन्ना भवति। तेन वयं वदामः खलु, भवतां जिह्वायाम् अथवा भवतां मुखे सरस्वती विलसति इति। कथं? वारं वारम् अभ्यासेन अथवा तपस्यया अथवा पूर्वकृतपुण्येन वा। एवं बहुधा कारणानि भवन्ति। परन्तु इदानीं वयं संस्कृतं पठन्तः स्मः, तर्हि पुण्यं तु कृतमस्ति। तत्रापि व्याकरणं पठन्तः स्मः, इतोपि पुण्यं, यतोहि मुखं व्याकरणं स्मृतं। तर्हि वारं वारम् अभ्यासेन सूत्राणि स्मर्यन्ते। तेन शुद्धतया स्पष्टतया वयं वाक्यानां प्रयोगं कर्तुं शक्नुमः। अभ्यासेन सर्वाणि सूत्राणि कण्ठस्थानि भवन्ति, अथवा विषयाः मनोगताः भवन्ति, हृद्गताः भवन्ति। तेन समये वयं वक्तुं शक्नुमः। अन्यथा मार्गे कश्चित् पृच्छति, तत्र ग्रामं गच्छति इत्यत्र केन सूत्रेण कर्मसंज्ञा भवति इति, तर्हि अहम् एकवारं गृहं गत्वा पुस्तकं दृष्ट्वा आगच्छामि इति वक्तुं शक्यते वा? नास्ति। तर्हि पुस्तकात् मस्तकं प्रति आगन्तव्यं ज्ञानम्। अतः पुस्तकम् आदौ आवश्यकम्, अनन्तरं तस्य ट्रान्स्फर् करणीयं, सम्प्रेषणं कर्तव्यं मस्तके। अतः पुस्तकात् मस्तकं प्रति आगच्छति तर्हि अधीतं सार्थकं भवति। तत्र कारणम् एतदेव अभ्यासः। तदर्थम् अयं सन्दर्भः आगतः इति उक्तवान्। विद्याम् अभ्यसनेनैव प्रसादयितुम् अर्हसि इति दिलीपवचनं, एतद् वसिष्ठवचनं। धन्यवादः महोदय, करोमि। अवश्यम्। अत्र कोऽपि वयसः निर्बन्धः नास्ति। बालो वा युवा वा वृद्धो वा सर्वोऽपि जनः कण्ठस्थीकर्तुं शक्नोति, विषयम् अवगन्तुं शक्नोति, अध्येतुं शक्नोति, स्मरणे स्थापयितुं शक्नोति। केवलं बालकस्य शीघ्रं स्मरणं भवति, कण्ठस्थीकरणं भवति। युवकस्य इतोपि किञ्चित् न्यूनं स्मरणम् अथवा अधिकसमयेन। यदि वृद्धावस्था वर्तते तर्हि इतोपि किञ्चित् समयः अपेक्षते, तावदेव। परन्तु न भवति इति नास्ति।
तादृशः भारः एव निष्कासनीयः। कण्ठस्थीकरणं न शक्यते, न भवति, समयः नास्ति, समयः कश्चन स्थापनीयः, स्वीकरणीयः, तदा अवश्यं सर्वेपि कर्तुं शक्नुवन्ति। अत्र बहवः इच्छाशक्तयः सन्ति, नाम इच्छाशक्तिः येषां वर्तते ते इच्छाशक्तयः अध्येतारः छात्राः सन्ति। अतः वयसः कोऽपि निर्बन्धः नास्ति। अत्र निवृत्ताः अपि बहवः सन्ति, ते पदात् निवृत्ताः, न तु ज्ञानात्, न तु अध्ययनात्। अतः एव ते अत्र कारके प्रविष्टाः। एवं युवकाः अपि सन्ति, बालकाः सन्ति, नाम अन्यत्र पाठ्यक्रमेषु अधीयानाः छात्राः सन्ति। अतः सर्वेषामपि अवस्थात्रयाणां नाम बाल, युवा, वृद्ध इति अवस्थात्रयाणामपि जनानाम् अयं पाठ्यक्रमः इदानीं चलति। अतः कस्यापि क्लेशः मास्तु। यस्य कस्यापि क्वचित् समस्या वर्तते, नाम सन्देहो वर्तते, तर्हि अवश्यं प्रष्टुं शक्नुवन्ति। तदर्थमेव अर्धघण्टा समयः अपि तदर्थमेव स्थापितः। 1 घण्टा इति पाठनसमयः, अर्धघण्टा इति समाधानसमयः। तत् मध्ये अपि भवितुमर्हति, अनन्तरमपि भवितुमर्हति, यथा यथोचितं भवन्तः प्रष्टुमर्हन्ति, पृच्छन्त्यपि। अतः सन्तोषस्य विषयः। प्रश्नाः भवन्ति चेदेव समाधानं प्राप्यते, तेन कश्चन आनन्दो भवति भवतामपि। अत्र मया न ज्ञातम् अथवा अन्यथा ज्ञातमासीत्, अन्यथा गृहीतमासीत्, तर्हि तस्य आशयः एवमस्ति इति प्रश्नकरणेन ज्ञायते। अतः प्रश्नं पृच्छामि चेत् मम अज्ञानम् इति मा चिन्तयन्तु। प्रश्नं पृच्छामि चेत् मम जिज्ञासा इत्येव, मम ज्ञानमित्येव। अतः सर्वेपि इतोपि सर्वेपि प्रश्नं पृच्छन्तु यत्र सन्देहो वर्तते। यदि भवतां सन्देहः नास्ति तर्हि मम सन्देहो वर्तते, अहं पृच्छामि, तर्हि भवतां कृतेपि अवकाशो भवति एकैकं स्वीकृत्य। यतोहि अस्माकं सविधे समयस्तु अस्ति, समयस्य न्यूनता नास्ति। सर्वेपि कारकप्रकरणम् अवगच्छेयुः, अवगत्य बोधयितुं शक्नुयुः। मया किञ्चित् किम् अधीतं, कारकप्रकरणम् अधीत्य अन्तिमं सूत्रं यदा समाप्यते तर्हि प्रथमं सूत्रं किम् इति न प्रष्टव्यं। सम्पूर्णं रामायणं श्रुत्वा रामस्य सीतायाश्च कः सम्बन्धः इति पृच्छ्यते चेत् कथं भवति? तद्वत् न भवेत्। तदर्थम् एवमेव रूपेण अभ्यासः कर्तव्यः। तत्र मध्ये मध्ये एतादृशवार्तिकान्यपि सन्ति, यावत् स्मरणं भवति। अतः कोष्ठकमपि मया प्रेषितं। तत् कोष्ठकम् एकवारं दिने पश्यन्ति तर्हि सूत्रस्य अर्थः एकम् उदाहरणं तत्र स्पष्टतया ज्ञायते। यदि इतोपि जिज्ञासा अस्ति व्याख्यानं पश्यन्तु, तत्र दलप्रयोजनादिकमस्ति, पुस्तकं पश्यन्तु। अतः महोदय, तत् कोष्ठकं दृष्टं, तत् उत्तमम् अस्ति, परन्तु भवता निर्मितं पीपीटी मध्ये उदाहरणानि उत्तमं रूपेण प्रसारितं। तत् पीपीटी कृपया प्रेषयतु, तर्हि पाठने अनुकूलता भविष्यति। पीपीटी प्रेषयामि अवश्यम्। एतद् इदानीं समाप्यते खलु, इदानीम् अपादानं यदा समाप्यते झटिति प्रेषयामि। एकैकं कारकं सम्पूर्णम् अपादानम् एकमेव पीपीटी मध्ये भविष्यति वा? एकमेव अस्ति, अतः तत् समाप्य प्रेषयामि इति। तदा नैरन्तर्यं भवति, कण्टिन्यूशन् भवति। मध्ये मध्ये कर्तनं कृत्वा प्रेषयामि, अधिकं प्रेषयामि तर्हि सर्वम् अजीर्णं भवति। अतः एकवारमेव प्रेषयामि, तर्हि आवर्तनार्थं सौकर्यं भवति। इदानीम् अभ्यासार्थं तु कोष्टकमस्ति, पुनः व्याख्यानं द्रष्टव्यं पुस्तकमस्ति। पीपीटी प्रेषयामि, अवश्यं प्रेषयामि। इदानीम् अपादानं यदा समाप्यते, परन्तु पीपीटी मध्ये उदाहरणानि उत्तमम् अस्ति। अधिकानि सन्ति, अहं प्रेषयामि अवश्यं। पीपीटी तु अवश्यं सर्वं यदस्ति मम सविधे सर्वं प्रेषयामि। अस्तु महोदय, अवश्यं। भवन्तः अभ्यासं कुर्वन्तु।
सूत्रं सूत्रस्य अर्थम् अर्थः इत्युक्ते वृत्तिः अत्र इदानीं ध्रुवोपायपादानम् इति अस्ति तर्हि अपायः विश्लेषः तस्मिन् साध्ये अवधिभूतं कारक ध्रुवम् अवधिभूतं कारकम् अपादानं स्यात् इति स्यात् इति यत्र आगच्छति तावत् यदि कण्ठस्थीक्रियते अवगत्य यदि अवगमनं भवति कण्ठस्थीकरणं सुलभं भवति तर्हि सर्वदा भवतां बुद्धौ भवति वारं वारं तत् स्मरामः भोजनसमये स्मरामः स्नानसमये स्मरामः निद्रासमये स्मरामः पाककरणे स्मरामश्चेत् तर्हि पुनः पठनीयं नास्ति आजीवनं तत् स्मरामः यतोहि इदानीम् इको एणचि इति सूत्रमस्ति कः न स्मरति सर्वे स्मरन्ति किमर्थम् इति चेत् वयं वारं वारम् अभ्यासं कुर्मः तद्वदेव अत्रापि इदानीं कोष्ठकं भवन्तः पश्यन्ति चेत् तत्र शार्ट् एण्ड् स्वीट् वर्तते केवलं सूत्रं सूत्रस्य अर्थः पुनः एकम् उदाहरणं तर्हि भवतां स्पष्टता भवति एतस्य सूत्रस्य अयमर्थः एतदुदाहरणम् इतोपि तस्य अर्थविषये सन्देहः अस्ति चेत् पुस्तकं व्याख्यानम् एतत् सर्वं द्रष्टव्यं तर्हि मूलं यदि मनसि स्थापयन्ति कण्ठस्थीकृत्य वा अथवा अन्येन प्रकारेण तर्हि सम्पूर्णं कारकं भवतां बुद्धिगतं भवति अन्यथा बहिर्भूतं भवति कारकं बहिर्गच्छति किमर्थम् इत्युक्ते बहूनि सूत्राणि भवन्ति तत्सर्वं बुद्धौ स्थापयितुं न शक्यते इति यदि भावना भवति तर्हि कारकप्रकरणम् अधीत्यापि बुद्धौ स्थापयितुं न शक्नुमः तेन विस्मरणं भवति एवं किञ्चित् प्रयासं कृत्वा इदानीमेव समयः कञ्चन समयं दत्वा कण्ठस्थीकरणं कुर्वन्ति अनन्तरं केवलम् आवर्तनं करणीयं नाम मध्ये मध्ये स्मरणं करणीयं तावदेव तेन सर्वदा भवति अधीतम् अध्ययनमिति कष्टकरं नास्ति स्मरणं कण्ठस्थीकरणम् अथवा अनन्तरकाले स्थापनमिति कष्टकरं वृक्षस्य नाम सस्यस्य आरोपणं कष्टकरं नास्ति तस्य पालनं तद्वत् कारकप्रकरणस्य षण्मासपर्यन्तम् अध्ययनमिति कष्टकरं नास्ति परन्तु आजीवनं तत् स्थापनं नो चेत् केवलं प्रमाणपत्रे डिग्री भवति नाम केवलं प्रमाणपत्रे नाम भवति अङ्काः भवन्ति बुद्धौ किमपि न भवति अतः इदानीं वारं वारम् अभ्यासं कुर्मः यदि अन्ते एकमपि सूत्रं स्मर्यते चेदपि जीवनं धन्यं भवति अतः अभ्यासं कुर्वन्तु वारं वारं प्रथमपत्रे वा द्वितीयपत्रे वा कुत्रापि ओके तर्हि अग्रे वार्तिकमस्ति यतश्चाध्वकालनिमानम् इति वयम् अग्रिमसप्ताहे पश्यामः अतः एवं मध्ये कश्चन प्रसङ्गः आगतः तदाधृत्य पुनः अप्रसङ्गः अपि आगतः एवम् उपदेशः अतः प्रतिवारम् उपदेशं न करोमि एकवारमेव अतः एतावत् यद् जातं ध्रुवोपाये इत्यतः केवलं सूत्रं यथा कोष्टके वर्तते तदनुसारं केवलम् एकवारं पुनः पुनः प्रतिदिनं किञ्चित् पठन्तु तेन स्वयमेव स्मरणं भवति कण्ठस्थीकरणं भवति तेन अग्रे भवतां लाभः इत्युक्ते मया एतद् अधीतं कश्चित् कदापि किमपि पृच्छति कारकविषये तर्हि एतत् सूत्रमस्ति अस्य सूत्रस्य अयमर्थः इति वदामः भवतामपि आनन्दः यः प्रष्टा वर्तते तस्यापि आनन्दः तर्हि अनेन अधीतमस्ति सम्यक् नो चेत् बहवः डिग्रीधारिणः भवन्ति पदवीधारिणः भवन्ति परन्तु ज्ञानं न भवति कदाचित् केषाञ्चन ज्ञानं भवति पदवी न भवति एवं प्रपञ्चे सर्वविधं वर्तते अतः तेषां विषये अस्माभिः चिन्ता न करणीयम् अस्माकं किं कर्तव्यम् इति चेत् एवं रूपेण अस्मिन् समये किञ्चित् समयं दत्वा विषयम् अवगच्छामः कण्ठस्थीकरणं कुर्मः तर्हि अस्य अभ्यासक्रमस्य यद् लक्ष्यमस्ति तत् सार्थकं भवति अतः अस्माकं लक्ष्यम् एतद् नास्ति यत् PPT दत्वा वा अथवा वीडियोस् दत्वा वा भवन्तः कालान्तरे परीक्षां लिखन्तु तर्हि एतदपि कर्तुं शक्यते इदानीं सप्ताहः भवति तर्हि अहं 10 वीडियोस् कृत्वा 10 दृश्यमुद्राणि संस्थाप्य भवताम् ईमेल् मध्ये प्रेषयितुं शक्नोमि
अनन्तरं भवन्तः प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति, नो चेत् परीक्षा लेखितुं शक्यते। यथा मूक्स् इत्यादिकं भवति तर्हि तत्र आदानं प्रदानं न भवति, वन् वे ट्राफिक् भवति। अस्माकं पद्धतिः, शास्त्राध्ययनपद्धतिः एवं साक्षात्। इदानीं तु वयं कालः अस्ति, परन्तु अस्मिन् सन्दर्भे अपि वयं साक्षात् अध्येतुं शक्नुमः, पुरतः उपविश्य दूरादपि अध्येतुं शक्नुमः। अयं कश्चन अवसरः अस्ति। तर्हि अवसरस्य सर्वेपि सदुपयोगं स्वीकुर्वन्तु, येन अस्माकमपि आनन्दः, भवतामपि आनन्दः, अस्य अभ्यासक्रमस्यापि सार्थक्यं भवति। एतदेव भवत्सु क्षम्यतां महोदय। धन्यवादः महोदय। अवश्यम्। अहं भवतः कोष्ठं कुत्र स्थापितवान् अहं न पुनः प्रेषयामि चिन्ता मास्तु। पुनः वाट्सप् मध्ये अहं प्रेषयामि। तस्य यदि मुद्रणं स्वीकुर्वन्ति शक्यते चेत् स्वीकुर्वन्तु। ब्लाक् एण्ड् वैट् स्वीकुर्वन्ति, कलर् मध्ये अस्ति, ब्लाक् एण्ड् वैट् आगच्छति, कोऽपि क्लेशः नास्ति। भवतां नेत्रस्य क्लेशः अपि न भवति। स्वीकुर्वन्तु। अहं पुनः प्रेषयामि महोदय, चिन्ता मास्तु। धन्यवादः महोदय। ओके, सम्यक्। तर्हि वयं महोदय पूर्वमेव पृष्टवान्, किन्तु सन्देहः किञ्चित् अस्ति। नदीतः इति वयं वदामः, तत्र प्रासादात् इति उदाहरणे उक्तवन्तः किञ्चित् अस्ति, किञ्चित् क्रिया अस्ति, आरोहणं लेवन्तक्रिया अस्ति इति तथा क्लारिफै कृतवन्तः तत्र। अत्रापि वयं गृहात् आगच्छामि इति अहं वदामि चेत् सामान्यतया गृहे एव अहम् उपविशामि, गृहात् बहिः आगच्छामि, तस्मात् अहं गृहात् आगच्छामि इति वदामि। किन्तु नदीतः इति अहं वदामि चेत् साक्षात् नदीतः जलतः अहं न आगच्छामि, नदी समीपे एव अहं। तर्हि तटात् आगच्छामि इति चलति। नदीतः इत्युक्ते नदीतः इत्येव न, तटादपि भवितुमर्हति। तर्हि कस्मात् त्वम् आगता इति तटादित्यपि उत्तरं भवितुमर्हति। केवलम् उदाहरणं तत्र नदीतः इत्युक्ते जलादेव खलु। नदी इत्युक्ते जलमेव भवति। तर्हि जलमित्युक्ते पुनः प्रश्नो भवति, कूप्याः जलं वा, नद्याः जलं वा, समुद्रस्य जलं वा इति। नद्याः इति उक्तवान्, केवलं तावदेव। अन्यान्यपि उदाहरणानि भवितुमर्हन्ति। कदाचित् अहं गृहस्य अन्तः एव नास्ति, तद् गृहस्य बहिः तिष्ठामि, तस्मात् आगच्छामि चेदपि गृहात् एव वयं वदामः सामान्यतया। तत्रापि विवरणं न अपेक्षते वा? गृहस्य अन्तः वा बहिः वा इति विवरणं सत्यं। तद्वत् अत्रापि नद्याः इति चेत् जलात् वा, जलस्य अन्तः वा, अथवा उपरिष्टाद् वा, अथवा तटाद् वा इति प्रश्नः न भवति सामान्यतया। तद्वदेव गृहात् इत्युक्ते गृहस्य अन्तः वा, अथवा प्रकोष्ठात् वा, बहिः वा इति प्रश्नः न भवति खलु। सामान्यतया गृहात् इति वदामः, तद्वत्। अस्तु, धन्यवादः। सत्यम्। अन्ये सर्वेपि अवगच्छन्तः सन्ति खलु? अन्ये सर्वेपि। कोऽपि प्रश्नः अस्ति चेत् अवश्यं पृच्छन्तु। एकवारं न अवगतं द्विवारं पृच्छन्तु, द्विवारं न अवगतं त्रिवारं पृच्छन्तु, कोऽपि क्लेशः नास्ति। परन्तु सर्वेपि अवगच्छेयुः। एवमेव किञ्चित् वार्तालापं कुर्वन्तु, येन येषां भाषाभ्यासः नास्ति अथवा संस्कृते कथनस्य अभ्यासः नास्ति, तेपि सम्यक्तया भाषितुम् अर्हन्ति। यतोहि इतोपि समयः अस्ति, परन्तु इदानीमेव आरम्भः कर्तव्यः।
दोषः भवतु चिन्ता नास्ति, अत्र वयमेव भवामः, अन्ये अत्र केपि न भवन्ति मूल्याङ्कनार्थं। दोषः भवति यदपि वयं तस्य शुद्धीकरणं कृत्वा वा अवगत्य वा वयं परस्परं विद्यायाः आदानं प्रदानं च कुर्मः। अतः सर्वेपि क्रियाशीलाः भवन्तु इति मम वाक्यस्य आशयः। सर्वेपि प्रष्टुमर्हन्ति, अतः अग्रिमसप्ताहपर्यन्तं भवन्तः सर्वेपि नवरात्रोत्सवे शक्तिधराः शक्तिस्वरूपाः भवन्ति, प्रष्टुं योग्याः भवेयुः। प्रश्नः भवति चेत् इतोपि जिज्ञासा वर्धते, पठनार्थं भवताम् इच्छाशक्तिर्वर्धते। वयं तूष्णीं भवामः, केवलं रेकार्ड् शृणुमः तावता पर्याप्तं नास्ति। केवलं रेकार्ड् इति आवर्तनं, ध्वनिमुद्रणम् अथवा दृश्यमुद्रणं केवलम् आवर्तनार्थमेव, परन्तु साक्षात् प्रश्नः भवेत्, साक्षात् अध्ययनं भवेत्, साक्षात् उत्तरं भवेत्। ओके, आम् एकैकं महोदय अग्रिम एकः प्रश्नः। भवान् कथनसमये एकस्य पदस्य अर्थं बोधयितुम् अर्थात् इति शब्दं इत्युक्ते इत्यर्थः, अर्थात् इत्युक्ते। तत्रापि पञ्चमी भवति, तत् केन तद् सूत्रेण? अव्ययं तत् सूत्रेण न भवति। पञ्चमी नास्ति, तत् अर्थादिति इत्युक्ते इत्यर्थे तत् अव्ययम्। अस्तु महोदय, अर्थात् इत्यपि अव्ययमस्ति। ओके, मीन्स् इत्यर्थः, मतलब इण्डिया मतलब। भुवः प्रभवः इति सूत्रे भुवः इति पदस्य विभक्ति भुवः इति षष्ठी, भूधातोः इत्यर्थः। भुवः इत्युक्ते अत एव भवनं भूः इति उक्तं खलु। अत्र भूशब्दः अपि अस्ति, भूः भुवौ भुवः इति भूमिः इत्यर्थेपि भूशब्दः अस्ति। अत एव तत्र कौमुदीकारः भवनं भूः इति लिखितवान्। भवनं भूः नाम व्युत्पत्तिशः तत्र भूधातोः इति अर्थः विवक्षितः, आवश्यकः। अतः भुवः इत्युक्ते भूलोकस्य इत्यर्थः नास्ति, भुवः इत्युक्ते भूधातोः इत्यर्थः इति वक्तुं भवनं भूः। भवनम् इत्युक्ते भूधातोः ल्युट् प्रत्ययः। भवनम् इत्युक्ते बिल्डिङ्ग् इत्यर्थः नास्ति। मम भवने एतावन्ति गृहाणि सन्ति इतिवत् तत्र भवनं नाम अपार्ट्मेण्ट्, गृहम् इति। अत्र भवनं नाम विद्यमानं, नाम भूधातोः यः अर्थः सत्ता, भूसत्तायाम् इति खलु। तर्हि भूधातोः यः अर्थः सः अत्र स्वीक्रियते। धन्यवादः। एवमेव अवश्यम्। ओके, तर्हि अग्रिमसप्ताहे पुनः मिलामः। धन्यवादः महोदय। धन्यवादः सर्वेभ्यः। धन्यवादः महोदय। धन्यवादः महोदय। नमस्कारः। धन्यवादः महोदय। धन्यवादः। नमस्कारः, धन्यवादः महोदय। नमस्कारः, धन्यवादश्च। अहं कोष्ठ